इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। पर्यावरणमन्त्री भूपेन्द्र यादवः प्रोक्तवान् यत् कानिचन राजनैतिकदलानि अरावली पर्वतमाला विषये सर्वोच्चन्यायालयस्य निर्णयं भ्रामकतया प्रसारयन्ति। तेनोदीरितं यत् सर्वकारः एतस्य संरक्षणाय पूर्णतया कटिबद्धः वर्तते। इसरो इति भारतीयान्तरिक्षानुसन्धानसङ्घटनेन अद्य आन्ध्रप्रदेशस्य श्रीहरिकोटातः स्वीयं सर्वाधिकभारयुतम् अन्तरिक्षयानं LVM-3 M6 इत्याख्यस्य अमेरिकीयसञ्चारोपग्रहस्य ब्लूबर्ड ब्लॉक इत्यस्य सफलं प्रक्षेपणं कृतम्। प्रबलकुज्झटिकाकारणेन अद्य दिल्ल्यां समीपवर्ति क्षेत्रेषु च नैकाः विमानसेवाः रेलसेवाः च बाधिताः। राष्ट्रपति पदासीना द्रौपदी मुर्मुः अद्य बरगढ़नगरस्य धनुयात्रायाः पवित्रावसरे ओडिशानिवासिभ्यः शुभकामनां प्रायच्छत्। अपि च भारतीया क्रिकेट क्रीडिका दीप्ति शर्मा स्वस्य क्रीडावृत्तौ प्रथमवारं महिलानाम् ICC T20 अन्ताराष्ट्रिय कन्दुकक्षेपकमानाङ्के शीर्षस्थानं प्राप्तवती। अथ वार्ताः विशदीकृत्य। वनजलवायु परिवर्तन मन्त्री भूपेन्द्र यादवः प्रोक्तवान् यत् कानिचन राजनैतिकदलानि विशेषतः कांग्रेस दलम् अरावली पर्वतमाला विषये सर्वोच्चन्यायालयस्य निर्णयं भ्रामकतया प्रसारयन्ति। सः अकथयत् यत् इमे सोद्देश्यं न्यायालयनिर्णयस्य दोषपूर्णव्याख्यां कुर्वन्ति तथा स्वस्वार्थसिद्धये एतस्य राजनैतिक उपकरणत्वेन उपयोगं कुर्वन्तः सन्ति। आकाशवाण्या सह एकस्मिन् विशिष्टसाक्षात्कारे यादवः अवदत् यत् नागरिकाः विपक्षस्य दुष्प्रचारेण भ्रमिताः नैव भविष्यन्ति। कांग्रेस तो झूठ और भ्रम इसमें फैलाने की कोशिश कर रही है। वास्तविकता तो यह है कि अरावली में जो लगभग मुझे जानकारी जो दी है कि 1100-1200 माइंस में राजस्थान में 700 तो अशोक गहलोत के ही समय में दी गई है। ऐसे भ्रामक आंकड़ों में जनता नहीं आ रही है, उनका झूठ लगातार फेल हो रहा है और सर्वोच्च न्यायालय का निर्णय अभी भी सर्वोच्च न्यायालय में ओपन है। तो अनावश्यक एक न्यायालय के निर्णय को अपना राजनीतिक हथियार बना रहे हैं जो उचित नहीं है। मन्त्री स्पष्टीकृतवान् यत् सर्वोच्च न्यायालयस्य निर्णयः अरावली क्षेत्रे अवैध खननस्य प्रतिषेधार्थम् अस्ति। कुछ लोगों ने भ्रम फैलाना शुरू किया, झूठ बोलना शुरू किया, जबकि वास्तविकता ये है कि अरावली में खनन माफिया को रोकने के लिए, अवैध खनन को रोकने के लिए, अच्छा इसकी परिभाषा कहीं भी उपलब्ध नहीं थी, कहीं भी उपलब्ध नहीं थी, कोई कानूनी परिभाषा नहीं थी। ये सर्वोच्च न्यायालय ने खनन क्षेत्र में अरावली में दोहन ना हो अपने निर्णय की अनुकूलता के लिए कि हम अरावली में खनन क्षेत्र रोकना चाहते हैं, मतलब इस क्षेत्र में एकदम खनन को रोका जाए और अवैध खनन को रोका जाए, इसलिए ये निर्णय आया। अरावली पर्वतमालायाः सामरिकमहत्त्वं प्रतिपादयन् श्री यादवः विज्ञापितवान् यत् क्षेत्रमिदं महत्त्वपूर्ण खनिजानां प्रमुखस्रोतभूतः अस्ति। एतत् तावत् देशस्य आर्थिक औद्योगिक विकासाय च अतीव आवश्यकं वर्तते। तेनोदीरितं यत् मोदी शासनम् एतस्य संरक्षणाय पूर्णतया कटिबद्धमस्ति। सम्पूर्ण साक्षात्कारः अद्य सायंकाले 10:07 आकाशवाण्यां 100.1 इत्यत्र सहैव FM गोल्ड वाहिन्यां सूर्य्योमे इति कार्यक्रमे प्रसारितः भविष्यति। अयं कार्यक्रमः अस्माकं दूरभाषतन्त्रांशे न्यूज़ ऑन एयर इत्यत्र अथ च न्यूज़ ऑन एयर ऑफिशियल इति YouTube वाहिन्यामपि साक्षात् प्रसारिष्यते। प्रधानमन्त्री नरेन्द्र मोदी श्वः उत्तरप्रदेशस्य लखनऊ नगरे पूर्वप्रधानमन्त्रिणः अटल बिहारी वाजपेयी वर्यस्य स्मृत्यां राष्ट्रप्रेरणास्थलस्य उद्घाटनं करिष्यति। प्रधानमन्त्री श्री नरेन्द्र मोदी अटल बिहारी वाजपेयी वर्यस्य 1,100 जन्मदिवसस्यावसरे लखनऊ नगरे गमिष्यति। अत्रावसरे 30,200 कोटिरूप्यकाणां राष्ट्रप्रेरणास्थलस्य उद्घाटनं श्रीमोदी करिष्यति। एतद्धि प्रशासनस्य समर्पितनेतृत्वस्य च प्रेरणादायक उदाहरणं भविष्यति। इसरो इति भारतीयान्तरिक्षानुसन्धानसङ्घटनेन अद्य आन्ध्रप्रदेशस्य श्रीहरिकोटातः स्वीयं सर्वाधिकभारयुतम् अन्तरिक्षयानं LVM-3 M6 इत्याख्यस्य अमेरिकीयसञ्चारोपग्रहस्य ब्लूबर्ड ब्लॉक इत्यस्य सफलं प्रक्षेपणं कृतम्।
एतत् प्रक्षेपणं सतीश धावनान्तरिक्षकेन्द्रात् भारतीयसमयानुसारं प्रातः 5:50 विहितम्। उड्डयनस्य 15 निमेषानन्तरं ब्लूबर्ड ब्लॉक द्वितीयमित्येतत् अन्तरिक्षयानात् पृथक् जातं स्वीयकक्षायां सफलतापूर्वकं च स्थापितम्। इसरो इत्यस्य अध्यक्षेण वी नारायण इत्यनेन अमेरिकीय AST स्पेस मोबाइल इति समवायस्य ब्लूबर्ड ब्लॉक द्वितीयमित्याख्यस्य सञ्चारोपग्रहस्य सफलप्रक्षेपणस्य प्रशंसा कृता। भारतात् अद्यावधिं यावत् प्रक्षेपितः सर्वाधिकभारयुतोपग्रहश्च एतत् वर्तते। एतत् प्रक्षेपणं न्यू स्पेस इंडिया लिमिटेड अथ च अमेरिकास्थितस्य AST स्पेस मोबाइल समवायस्य च मध्ये सञ्जातायाः वाणिज्यिकसन्धेः अन्तर्गतं प्रारब्धम्। अवधेयं यत् न्यू स्पेस इंडिया लिमिटेड इत्येतत् इसरो इत्यस्य वाणिज्यिकशाखा वर्तते। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एयर चलदूरभाषीयतन्त्रांशे अपि समुपलब्धो भविष्यति। प्रबलकुज्झटिकाकारणेन अद्य दिल्ल्यां समीपवर्तिक्षेत्रेषु च नैकाः विमानसेवाः रेलसेवाः च बाधिताः। आकाशवाण्याः सह संवादे दिल्ली विमानपत्तनस्य एकेन अधिकारिणा उक्तं यत् इन्दिरागान्धी अन्ताराष्ट्रियविमानपत्तने अल्पदृश्यता कारणेन 16 विमानसेवाः निरसिताः। भारतीयरेलविभागस्य दिल्लीसंभागेन उक्तं यत् 50 रेलयानानि 6 होराविलम्बेन सञ्चाल्यन्ते इति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य बरगढ़नगरस्य धनुयात्रायाः पवित्रावसरे ओडिशानिवासिभ्यः शुभकामनां प्रायच्छत्। एकस्मिन् सामाजिकसञ्जालीयसन्देशे राष्ट्रपतिना आशा प्रकटिता यत् पौराणिककथासु आधारितम् एतत् प्रदर्शनं समाजे आध्यात्मिकचेतनां सांस्कृतिकगौरवं च वर्धिष्यति। विश्वप्रसिद्धा इयं धनुयात्रा यस्तु 11 दिवसीयः विशालः मुक्ताकाशरङ्गशाला महोत्सवः अस्ति तथा च कृष्णकंसयोः पौराणिकगाथां चित्रयति अद्य सायङ्काले तावत् ओडिशाराज्यस्य बरगढ़नगरे समारप्स्यते। केन्द्रीय कृषिमन्त्री शिवराज सिंह चौहानः प्रोक्तवान् यत् विकसित भारत जी रामजी इत्यस्याः योजनायाः अन्तर्गतं केन्द्रसर्वकारस्य योगदानं समेध्य 95,000,000,000 यावत् संवर्धितम्। अपरत्र मनरेगायां तावत् एतत् योगदानं 86,000,000,000 आसीत्। श्रीचौहानः अवदत् यत् अनेन ग्रामीणाजीविकायै सर्वकारस्य समेधमानं समर्थनं दृश्यते। आङ्ग्लदैनिकपत्रस्य एकस्मिन् लेखे श्रीचौहानः असूचयत् यत् राष्ट्रपतिना 25,200 विकसित भारत गारंटी रोजगार एवं आजीविका मिशन अधिनियमाय स्वीकृतिः प्रदत्ता। सः अवोचत् यत् अस्याः योजनायाः अन्तर्गतं राज्यानि केवलं कार्यान्वयनसंस्थाः एव न अपितु विकासे सहयोगशालिन्यः संस्थाः भविष्यन्ति। मन्त्रिमहोदयः विज्ञापितवान् यत् मनरेगायाः अन्तर्गतं UPA सर्वकारेण केवलं 13,000,000,000,200,000,000 व्ययीकृतानि। अपरत्र मोदी सर्वकारेण 53,000,000,000,800,000,000 धनं व्ययीकृतम्। केन्द्रीय मन्त्रिमण्डलेन 15,12,000,000,000 दिल्ली मेट्रो रेल परियोजनायाः 5म चरणाय अनुमतिः प्रदत्ता। मन्त्रिमण्डलस्य उपवेशनानन्तरं सूचनाप्रसारणमन्त्री अश्विनी वैष्णवः अवोचत् यत् अस्मिन् चरणे 3 रेलपरियोजनाः पूर्णाः भविष्यन्ति। अनेन विस्तारेण सह दिल्ली मेट्रो सेवा 400 किलोमीटर मिता भविष्यति। ये जो 3 आज कॉरिडोर्स अप्रूव हुए हैं, रामकृष्णा आश्रम आरके आश्रम मार्ग से इंद्रप्रस्थ 9.9 किलोमीटर्स एट एन इन्वेस्टमेंट ऑफ 9,570 crores, एरोसिटी टू एयरपोर्ट टर्मिनल 1 2.3 किलोमीटर्स 1,419 crores, तुगलकाबाद टू कालिंदी कुंज 3.9 किलोमीटर्स 1,024 crore। इस एक्सपेंशन से दिल्ली में 33,000 टन CO2 एमिशन एवरी ईयर विल बी सेव्ड। भारतीया महिला क्रिकेट क्रीडिका दीप्ति शर्मा स्वस्य क्रीडावृत्तौ प्रथमवारं महिलानां ICC T20 अन्ताराष्ट्रिय कन्दुकक्षेपकमानाङ्के शीर्षस्थानं प्राप्तवती। श्रीलङ्कादलेन सह प्रवर्तमानायां शृङ्खलां तया इयमुपलब्धिः सम्प्राप्ता। इति वार्ताः।